नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकम् दक्षचरितौ चित्रकेतुवाख्यानौ प्रास्तु भगवन्नपरोहिनं व्यथितसर्गविवृद्धिकामः आविर्बभूविध तदा लसदष्टबाहुस्तस्मै वनं दधि धत्तां च वधूमसिग्नीं तस्यात्मजास्त्वयुतमीश पुनःसहस्रं श्रीनारदस्य वचसा तव मार्गमापो नैकत्रवासमृषये स मुमोचशापं मेने षष्ट्या ततो दुहिदृभिसृजदकुलौघात्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मिदमजामयदिद्रमाजो देव त्वदीयमहिमा खलु सर्वजयित्र प्राक् शूरसीनविषये किल चित्रकेतु पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमध तत्र हते सपत्नीह्यदवशस्तव माययासौ तं नारदस्तु सममङ्गिरसादयालु सम्प्राप्य तावदुपदर्श्य सुदस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चनविधौ नृपतिं नयुङ्क्ता स्तोत्रं च भद्रमपि नारदोधलब्ध्वा तोषाय शेषवपुषो ननु ते तमस्य विद्याधराधिपतितां स हि सप्तरात्रे तस्मै मृणालधवलेन सहस्रशीर्ष्णरूपेण बद्धनुदि सिद्धगणामृतेन प्रदुर्भवन्नचिरतोनुदिभिप्रसन्नो दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाध त्वद्भक्तमौलिरथ सोऽपि च लक्ष लक्ष वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभि सङ्गादिरेकरहितो लितं चार अत्यन्तसङ्गविलयाय भवत्प्रणु नूनं सरूप्य गिरिमाप्य महत्समाचे दिशङ्गमङ्गकृतवल्लभमङ्गजारिम् तम शङ्करं परिहसदु मयाभिषेपे दिस्भ्रमस्त्वयमयाचित शापभूक्षो वृत्रासुरत्वबुभगम्य सुरैद्रयोधी भक्त्यात्मतत्वगधनै समरेविचित्रं शत्रुरपि भ्रमवपास्य गद पदंते त्वत्सेवनेदा दिदिरिन्द्रवधोद्यताभि तान् प्रत्युदीन्द्रसुहृदो मरुदोऽभिलेभि दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव पवनालयेश